शङ्करोवाच यः पूजयेत् परात्मानं श्रीमुष्णेशं महाप्रभुं वराहस्य सहस्रेण नाम्ना पुष्पसहस्रकैः हतकण्टकसाम्राज्यं लभतेनात्र संशयः श्रीपार्वती उवाच किं तन्नाम सहस्रं मे येन साम्राज्यमाप्नुया ब्रूहि शङ्कर तत्प्रीत्या वराहस्य महात्मनः श्रुत्वा वराहमाहात्म्यं न तृप्तिर्जायते क्वचित् को नु तृप्येदधनुवृत् गुणसारविदां वर श्रीशङ्करोवाच शृणु देवी प्रवक्ष्यामि पवित्रं मङ्गलं परं धन्यं यशस्यमायुष्यं गोप्याद्गोप्यतरं महत् इदं पुराण कस्यापि प्रोक्तं गोप्यं तवापि च तथापि च प्रवक्ष्यामि मदङ्गार्धशरीरिणी सदाशिवो ऋषिश्चस्य वराहो देवता स्मृतः चन्दोऽनुष्टुप् विश्वनेता कीलकं च शराग्रभृत् ह्रीं बीजम् अस्त्रं क्लीं कारः कवचं श्रीमिह उच्यते विश्वात्मा परमो मन्त्रो मन्त्रराजं उदीरयेत्